विचारसार परमाम् आद्यां जगद्व्यापिनीं वीणा पुस्तकधारिणीमभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थिताम् वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। आदिगणस्य परस्मैपदिनः केचित् धातवः अस्माभिः दृष्टाः। अधुना आत्मनेपदिनः विचार्यन्ते। तत्र आदौ एध धातु एध वृद्धौ इति धातुः। एध इत्यत्र अकारः धकारस्य धकारात् अकारः अनुनासिकः अनुदात्तश्च। स्वरः कः? धातोस्वरः उदात्त उदात्तेत्। उदात्त उदात्तेत्। उदात्त अनुदात्तेत्। उदात्त अनुदात्तेत्। उदात्त अनुदात्तेत्। एध वृद्धौ इति उदात्त उदात्त अनुदात्तेत्। उदात्तत्वात् एकाच उपदेशे अनुदात्तादिति किं निषेधः न स्यात्। तस्मादयं धातुः सेट् भवति। धातुः अनुदात्तः अनुदात्तेत् भवति। अयं धातुः अनुदात्तेत्वात् आत्मनेपदं भवेत्। एतस्मात् धातोः अनुदात्तनित आत्मनेपदम् इति अस्मात् धातोः आत्मनेपदं भवेत्। आत्मनेपदप्रत्ययाः भवेयुः। के प्रत्ययाः आत्मनेपदसंज्ञकाः भवन्ति। आत्मनेपदसंज्ञाविधायकं सूत्रं किम्? आत्मनेपदसंज्ञाविधायकं सूत्रं पृष्टं मया, न तु आत्मनेपदप्रत्ययविधायकं सूत्रम्। तङानावात्मनेपदम् अनुदात्तनित आत्मनेपदम्। तङानावात्मनेपदं न अनुदात्तनित आत्मनेपदं, तत्तु अन्यत्। अनुदात्तनितः आत्मनेपदम् इति अनुदात्तविधायकं सूत्रं, किन्तु तङानावात्मनेपदम् इति अनुदात्तसंज्ञासूत्रम्। अनुदात्तसंज्ञाविधायकं सूत्रं तङानावात्मनेपदम् इति। तङ् नाम किं? प्रत्याहारः। तत्र के प्रत्ययाः भवेयुः तङ् प्रत्याहारे? तिङ् अत्र तिङ् प्रत्ययाः के वर्तन्ते?
तिप् तस्य छि तिप्तस्य सिप्तस्थ मिप् वस्मस् त आतां च थास् आतां त्वम् इट् वहि महिं त आतां च थास् आतां त्वम् इट् दहि महि वहि महिं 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 अयम् इट् अन्यः इट् आगमः अन्यः आर्धधातुकस्य बलादेः इति इट् आगमः वर्तते सः इट् अन्यः अयम् इट् प्रत्ययः सः आगमः अयं प्रत्ययः इति द्वयोः भेदः वर्तते तङ् इत्यस्ति तङानावात्मनेपदम् इत्यत्र तङ् इत्यस्ति तत्र तकारः प्रत्ययः प्रथमः प्रत्ययः नकारः महिं इत्यत्र इत्संज्ञकः मध्ये आदिरन्त्येन सहेता इति अनयोः प्रत्याहारः भवति तङ् नाम एते नव प्रत्ययाः त आतां च थास् आतां ध्वम् इद् वहि महिं इति एते नव प्रत्ययाः तस्मात् एधधातुः अनुदात्तेत धातुः तस्मात् एधधातोः आत्मनेपदप्रत्ययाः भवेयुः एते प्रत्ययाः भवेयुः इत्यर्थः यदा लकारस्य स्थाने तिङ् प्रत्ययाः आदिश्यन्ते तदा एते एव प्रत्ययाः स्युः न तु तिप् इत्यादयः न तु परस्मैपदप्रत्ययाः विचार्यते एध धातुः एध इत्यत्र अकारः इत् उपदेशे जनुनासिक इत् इति अकारः इत्संज्ञको भवति तस्य लोपः इति लोपो भवति तस्मात् एध इत्येव शिष्यते एध लट् लकारः लट् इत्यत्र अयं कर्तरि कर्तरि लट् लकारः कर्तरि लट् लकारस्य स्थाने लट् इत्यस्य स्थाने लः एव अवशिष्यते अन्ये सर्वे इत्संज्ञकाः तकारः इत्संज्ञकः हलन्त्यम् इति अकारः अपि उपदेशे जनुनासिक इत् इति इत्संज्ञको भवति तस्मात् लकारः एव अवशिष्यते तस्मादेव अयं लकारः इत्युच्यते लट् लकारः लकारः इति किमर्थम् उच्यते सर्वेष्वपि दश लट् लिट् इत्यादिषु लकारः एव शिष्यते अन्ये इतः तस्मादेव लकाराः दश लकाराः पूर्वं भवद्भिः प्रायः न ज्ञातं यदा लकारः इति वयं श्रुतवन्तः तदा अस्माभिर्न ज्ञातं प्रायः यदा लघुसिद्धान्तकौमुदीं पठामः तदैव ज्ञायते एध लकारः अधुना लस्य तिबादयः तिप्तश्चि इति विधायकं सूत्रं लस्य तिबादयः इति तिप्तश्चि इति सूत्रं वर्तते अयमेव तिबादि तिङ् प्रत्यय विधायकं सूत्रम् इदमेव तिङ् प्रत्यय विधायकं सूत्रं तत्र तिङ् प्रत्ययेषु कः प्रत्ययः भवेदिति चेत् तत्र नव परस्मैपदप्रत्ययाः वर्तन्ते नव आत्मनेपदसंज्ञकाः वर्तन्ते अत्र नव परस्मैपदप्रत्ययाः न भवेयुः नव
आत्मनेपदप्रत्ययाः आत्मनेपदसंज्ञकाः एव भवेयुः। किं सूत्रं तत्र? तङ्गानाम् आत्मनेपदम्। तङ्गानाम् आत्मनेपदम् इति न, अनुदात्तनित आत्मनेपदम्। अत्र तदपि स्मर्तव्यम् अस्माभिः। अनुदात्तनित आत्मनेपदम्, आत्मनेपदम् इति सूत्रे, इति सूत्रात् अत्र आत्मनेपदसंज्ञकाः एव प्रत्ययाः भवेयुः। तत्रापि नव सन्ति, नवसु कः प्रत्ययः स्यात्? तत्र एतत् सर्वं प्रथममध्यमोत्तमाः एतत् सर्वम् अस्माभिः स्मर्तव्यं। तत्र प्रथमतः आदौ अस्माभिः द्रष्टव्यं कस्मिन् अर्थे एतत् धातुः प्रयुज्यते। उत्तमपुरुषः, शेषे प्रथमः, तानि सर्वाणि सूत्राणि स्मर्तव्यानि। प्रथमपुरुषः वा, मध्यमपुरुषः वा, उत्तमपुरुषः वा, तत्र एकवचन, द्विवचन, बहुवचन, तत्सर्वं विचार्य अधुना अस्माभिः प्रथमपुरुषस्य एकवचनं स्वीक्रियते। एधधातुः त इति। अत्र तकारः अकारः उभावपि स्तः। एध त। अधुना किञ्चित् सूत्रम् आवश्यकम्। टित आत्मनेपदानां तेरे। टितः नंबर 3479। अत्र ए इति लुप्तप्रथमाकं पदम्। तत्र प्रथमा विभक्तिः एकवचनं वर्तते, किन्तु तत् लुप्तं भवति, तस्मान्न दृश्यते, ए इत्येव दृश्यते। एः इति स्यादन्यथा। यदि प्रथमा विभक्तिः दृश्येत तर्हि एः इति स्यात्, किन्तु अत्र एः इति नास्ति, ए इत्येव अस्ति, किन्तु तत् प्रथमा विभक्ति, तत् प्रथमान्तमेव पदं, तस्मात् लुप्तप्रथमा इत्यवगन्तव्यम्। प्रथमा विभक्तेः एकवचनस्य लोपः अभवत्, तस्मात् ए इत्येव। लस्य इत्यनुवर्तते। लस्य तृतीय परश्च धातोः एतावदेव पर्याप्तं। धातोः इत्यादीनाम् आवश्यकता नास्ति। टितः लस्य, टितः इति लस्य इत्यस्य विशेषणं। टितः लस्य, टितः लस्य स्थाने ये आदेशाः भवन्ति तेषु ये आत्मनेपदाः आदेशाः भवन्ति। लस्य स्थाने एव आत्मनेपदप्रत्ययाः आदेशाः भवन्ति। तस्मात् टितः लस्य आत्मनेपदानां तेः स्थाने, अत्रापि
कुत्रापि स्थाने इति चेत् अवगमने काठिन्यं भवेत्। तस्मात् अत्र दोषः नास्ति, किन्तु जनाः एवं चिन्तयन्ति आदेशः कुत्र भवेदिति जनैः न अवगम्येत। तेः स्थाने ये आदेशः टितः लस्य नाम टित् लकारः इत्यर्थः। के लकाराः टितः भवन्ति? लट् लिट् लट् लिट् लुट् लृट् लेट् लोट्, एते षड् लकाराः टितः भवन्ति। अन्ये लकाराः ङितः भवन्ति। चत्वारः लकाराः ङितः भवन्ति, षड् लकाराः टितः भवन्ति। कति लकाराः वर्तन्ते? 10 लकाराः। टितः लस्य नाम ये टितः लकाराः वर्तन्ते, टित् लकाराः वर्तन्ते, तेषां स्थाने यदा आत्मनेपदप्रत्ययः तस्य आदेशो भवति, तदा तेषां टेः स्थाने, आत्मनेपदप्रत्ययानां टेः स्थाने, टी नाम टेः इति, टी इत्यस्य षष्ठी एकवचनं टेः इति, षष्ठी एकवचनं टेः इति। टी नाम किम्? टी इति संज्ञा। किं टी इत्यस्य सूत्रं किं वर्तते? टी संज्ञा विधायकं सूत्रं, टी संज्ञा विधायकं सूत्रं किञ्चित् वर्तते, अचोन्त्यादि टी। एतदेव कंठस्थीकरणस्य प्रयोजनं। कंठस्थीकरणीयम् इति अस्माभिः किमर्थम् उच्यते चेत् टी इति किम् इति जनाः न जानन्ति, अन्यथा वक्तुं न शक्यते। टी इति यत् अस्पष्टरूपेण किञ्चित् भाति मनसि, किन्तु स्पष्टतया किमिति न ज्ञातुं पार्यते। टी नाम अचोन्त्यादि टी। अचां मध्ये यः अन्त्यः अच् सः आदिर्यस्य समुदायस्य तत् टिसंज्ञकं भवति इति। टी नाम यदि आत्मन् इति अस्ति चेत् आत्मन्, अत्र टिसंज्ञकं किं भवति? मकाराद् उपरि यः अकारः वर्तते, अन् इति, एतत् टी। टेः स्थाने एकारः आदेशो भवेत् इति सूत्रम्। वृद्धौ टित आत्मनेपदानां टेरे टितो लस्य आत्मनेपदानां टेः एत्वं टितः लस्य, टितः लकारस्य आत्मनेपदानां टेः स्थाने एत्वं, टेः एत्वं नाम टेः स्थाने ए इत्यादेशो भवति इत्यर्थः। त इत्यस्ति, तत्र अत्र टी
टिसञ्जकं किम्? अ इति टिसञ्जकम्। तकारश्च अकारश्च उभौ वर्तेते, तत्र अकारः एव टिसञ्जकं भवति। अस्य अकारस्य स्थाने ए आदेशो भवेत्। टित आत्मनेपदानां टेरे। एतस्मात् पूर्वं अस्तु, एतस्मात् पूर्वम् अस्माभिः शप् न आनीतः। एध प्लस ता, अयं कर्तरि वर्तते, सार्वधातुकम् अपि, अस्य सार्वधातुकसंज्ञा अपि वर्तते। कर्तरि सार्वधातुके धातोः शप्, सार्वधातुके कर्तरि शप्। एध अ ता, एध अ, एध इति भवेत्, एध ता। अधुना सार्वधातुके टित आत्मनेपदानां टेरे। इति एधते इति भवेत्। एधते, एधवृद्धौ वर्धते, ग्रोस्। एधते इत्यस्य वर्धते इति या ततः परम् आतो ङितः, आतः ङितः, षष्ठी एकवचनं, ङितः षष्ठी। नंबर 7 to 81. सार्वधातुके ईय इति, ईय इत्यस्ति, ईय प्रथमान्तम्। अतो येयः, येयः इत्यत्र इयः, इयः इत्यस्ति, तत्र इयः इत्येव भवतु, इयः, इयः, इयः इति प्रथमान्तं, तत्र ईय इत्यस्ति। ततः परम् उच्चारणार्थः कश्चन अकारः अस्ति। अत्र अकारस्य आदेशः नास्ति, अकारस्य आदेशो न भवेत्, अकारः उच्चारणार्थः एव। इय इति, इ इत्येव आदेशः, अकारः उच्चारणार्थः। इयः, अतः इत्यस्ति, अतः या न, या इति नास्ति, या इति नास्ति। पंचम्यन्ततया विपरिणामः करणीयः, तस्माद् अङ्गादिति भवेत्। अङ्गात्, एतावत् पर्याप्तमिति मन्ये।
अतः अंगात् तन्नाम अदन्तादंगादिति भवेत्। अदन्तात् अंगात् अदन्तात् अंगात् परस्य सार्वधातुके इत्यस्ति किम् ङितः अवयवस्य आतः स्थाने ईय आदेशः अदन्तादंगात् परस्य अदन्तात् नाम अकारान्तादंगात् परस्य सार्वधातुकस्य ङितः ङित् प्रत्ययः स्यात्। अंगात् परः प्रत्ययः एव स्यात्। सः प्रत्ययः ङित् स्यात्। सार्वधातुकः सार्वधातुकम् अपि स्यात्। तस्य अवयवस्य प्रत्ययस्य अवयवः आकारः आत् आत् इति आकारः आतः स्थाने नाम आकारस्य स्थाने आत् इति तपरकरणम् आतः स्थाने आकारस्य स्थाने ईय इति आदेशः स्यात्। इयः नाम ईय ईय इति आदेशो भवेत्। अतः परस्य ङिताम् आकारस्य ईय स्यात्। अतः परस्य अकारात् परस्य नाम अकारान्तादंगादुत्तरस्य ङिताम् आकारस्य ङित् प्रत्ययानाम् आकारस्य स्थाने ईय आदेशः स्यात्। प्रथमपुरुषस्य द्विवचनम् आताम् इत्यस्ति। आताम् अत्र शप् एध अ आताम् एध आताम् एवं भवेत्। आताम् अत्रापि टित आत्मनेपदानां टेरे एध प्लस आ ते आम् इत्यस्य ए इत्यादेशः भवेत्। एध आते अधुना किं भवेत् अत्र अकारान्तम् अङ्गं वर्तते। अकारान्तादङ्गाद् उत्तरस्य आकारस्य ङित् अयं ङित् अयं प्रत्ययः ङित् भवति। कथं ङित् भवेत्? ङित् संज्ञकः कथं भवेत्? आताम् आते अयं ङित् प्रत्ययः तस्य ङित्वं कथं स्यात्? चिन्त्यताम्।
अपित् सार्वधातुकमपित् इत्यस्ति। यत् पित् भिन्नं सार्वधातुकं तत् ङित् स्यात्। आताम् इत्येतत् सार्वधातुकं। कथं सार्वधातुकं भवति? तिंशित् सार्वधातुकमिति। अत्र पित्वं नास्ति, आताम् इत्यत्र पित् नास्ति, तस्माद् अपित्। अपित्वात् तस्य ङिद्वत्वं भवति, ङित्वम् अतिदिश्यते। Therefore it is ङित्। ङित् सार्वधातुकं। तस्मात् एध अकारान्तादङ्गात् परस्य ङित् सार्वधातुकस्य, ङित् सार्वधातुकस्य अवयवः यः आकारः वर्तते तस्य स्थाने इय् इति आदेशो भवेत्। तस्मात् एध इय् ते इति स्यात्। तत्र यकारः अस्ति, ततः परं तकारः अस्ति। लोपो व्योर्वलि इत्यस्ति। लोपो व्योर्वलि। अयं वल् व्यो वकार यकारयोः लोपो भवति वलि परे। लोपो व्योर्वलि इति यकारस्य लोपो भवेत्। व्योर्वलि इति यकारस्य लोपः। अत्र एध न एध इति न एध एध इते इति स्यात्। एध इते। अधुना आद्गुणः। इति गुणादेशो भवेत्। एधेते इति स्यात्। एधेते, एधते, एधेते। झ त आतां झ। एध शबागमः शप् शप् प्रत्ययः। एध झ इत्यस्ति। अत्र झोऽन्तः इति सूत्रं वर्तते। झकारस्य स्थाने अन्त आदेशो भवेत्। झोऽन्तः। झकारस्य स्थाने अन्त इति आदेशो भवेत्। एध प्लस अन्त, अन्त इति स्यात्। अधुना टित आत्मनेपदानां टेरे इति अकारस्य स्थाने ए आदेशो भवेत्। एध प्लस अन्ते। अधुना अत्र अकारः अस्ति, अत्राप्यकारः अस्ति। किं भवेत्? अपदान्तः अकारः वर्तते। अतो गुणे, अतो गुणे इति एकादेशो भवेत्। एधन्ते। थासः से
इत्यस्ति। थासः से थासः इति षष्ठ्यन्तं से इति लुप्तप्रथमान्तम्। 3 4 लस्य अस्तु। टितः लस्य थासः स्थाने से आदेशः। टितः लस्य स्थाने तास् आदेशो भवति। तत्तु पूर्वमेव अभवत्। थासपि आदेशः एव। अधुना तस्य स्थाने तासः स्थाने से इत्यादेशो भवेत्। थास् इति थास् इत्यत्र तस्य से इत्यादेशो भवेत्। कुत्र आदेशो भवेत्? न कुत्र से इति कुत्र अलोन्त्यस्य इत्यस्ति। अन्त्यस्य स्थाने भवेद्वा? अलोन्त्यपरिभाषया थास् इत्यस्य अन्त्यस्य स्थाने से आदेशो भवति किम्? चिन्तयतु। न अत्र अनेकाल्त्वं वर्तते। सकारः एकारः इति अनेकाल्त्वं वर्तते। अनेकाल्चित् सर्वस्य इति अनेकाल्त्वात् सर्वस्य स्थाने आदेशो भवेत्। सर्वस्य थास् इत्यस्य स्थाने से इत्यादेशो भवेत्। अनेकाल्त्वात् सर्वादेशः। यदि अयं से इत्येतत् एकाल् स्यात् तर्हि अन्त्यस्य स्थाने एव स्यात्। किन्तु अयं न एकाल्, अनेकाल्त्वं वर्तते। तस्मात् सर्वस्य थास् इत्यस्य स्थाने आदेशो भवेत्। अत्र अपरः प्रश्नः वर्तते। थास् इत्यत्र इत् सकारः इत् भवति किम्? न भवेत्। हलन्त्यं हलन्त्यम् इति इत् संज्ञकं भवेत् खलु सकारः। हलन्त्यम् इति इत् संज्ञा भवेद्वा न वा? यदि न भवति कस्मान् न भवति? न विभक्तौ तुस्माः। अस्य विभक्ति संज्ञा कथं भवेत्? विभक्तिश्च सुप् च तिङ् च सुपः च तिङश्च विभक्ति संज्ञाः भवन्ति। विभक्तिश्च इति सूत्रमस्ति। तस्मादस्य विभक्ति संज्ञा भवति। विभक्ति संज्ञा हेतोः न विभक्तौ तुस्माः इति सकारस्य इत् संज्ञा न भवेत्। तस्मात् थास् इत्येव शिष्यते। तस्य सम्पूर्णस्य थासः स्थाने से इत्यादेशो भवेत्। अनेकाल्त्वात् सर्वादेशो भवेत्। एध थास् थासः स्थाने से आदेशः। एध से इत्यस्ति। शप्
एध से एधसे एधसे मध्यम पुरुष आथाम इत्यस्ति आथाम एध आथाम थास आथाम तत्र आथाम अत्रापि टित आत्मनेपदानां टेरे इति अत्रापि एध आथाम शप् एध आथाम टित आत्मनेपदानां टेरे इति भवेत् एध आथे इति स्यात् अधुना आतो ङितः आतो अत्र ई आदेशो भवेत् एध ईय थे इति भवेत् लोपो व्योर्वलि इति यकारस्य लोपः ततः परं गुणः आद्गुणः इति गुणः एधे थे इति स्यात् आतो ङितः इति प्रवर्तते तस्य बहुवचनं ध्वम् तत्रापि सरलमेव ध्वम् इत्यत्र टेरे इति टित आत्मनेपदानां टेरे इति एध ध्वम् इत्यस्ति टित आत्मनेपदानां टेरे इति एधध्वे इति भवेत् एधध्वे एध इट् इट् इत्यत्र टकारः इत् एध इ इति स्यात् एध इ शप् आद्गुणः एधे एधे एध एध प्लस वही शप् एध वही किं भवेत् अत्र वही इत्यत्र इकारस्य स्थाने ए आदेशो भवेत् एध वहे इति स्यात् अधुना किं भवेत् अतो दीर्घो यञि अतो दीर्घः ययि इति एधावहे तथैव एधामहे इति महिङ् इत्यस्ति तत्र ङकारः इत् एधामहे इति भवेत् इयं किञ्चित् वर्तते परस्मैपदेषु एकवचनप्रत्ययाः सर्वेपि पितः भवन्ति तिप् सिप् मिप् इति ते पितः भवन्ति तस्मात् तेषां ङित्वं वा कित्वं वा न स्यात् सार्वधातुकम् अपित् इति ङित्वं न स्यात् एकवचनानां परस्मैपदेषु अपि च लिट् लिटि
लिटि अपि कित्वं न स्यात्। किमर्थं कित्वं न स्यात्? असंयोगा लिट् कित्, तत्र अपित् इति वर्तते। तस्मात् एकवचनप्रत्ययानां कित्वं तत्र न स्यात् परस्मैपदेषु। किन्तु अत्र तथा नास्ति। आत्मनेपदेषु सर्वेपि प्रत्ययाः अपितः एव। अत्र पित्वं कस्मिंश्चिदपि प्रत्यये कित्वं नास्ति, पित्वं नास्ति, सर्वेपि अपितः, अपित् प्रत्ययाः। तस्मात् सर्वेषामपि प्रत्ययानां सार्वधातुकसंज्ञा चेत् ङित्वं स्यात्, सार्वधातुकमपित् इति। लिटि अपि तेषां कित्वं स्यात्, असंयोगा लिट् कित् इति। एतत् अस्माभिः स्मर्तव्यम्। अयमेव परस्मैपदानाम् आत्मनेपदानाम् अयं भेदो वर्तते। अधुना लिट् लकारः, तत्र किञ्चित् सूत्रम् अपेक्षितम्। इजादेश्च गुरुमतो नृच्छः। इजादेः इति पंचमी, गुरुमतः अनुच्छः इत्यपि पंचमी, अनुवृत्तिः नंबर 36. लिटि आम धातोः प्रत्ययः परश्च। इजादेः गुरुमतः अनुच्छः इत्येते त्रयः अपि धातोः इत्यस्य विशेषणानि भवन्ति। इजादेः गुरुमतः अनुच्छः इति आदौ निक्षिप्यते। अनुच्छः इजादेः गुरुमतः धातोः परः आम प्रत्ययः स्यात् लिटि परे। अनुच्छः इत्यत्र समासः ऋच्छ, ऋच्छ इति धातुः न ऋच्छ अनृच्छ, न ऋच्छ अनृच्छ, अनृच्छ इति नञ्यतत्पुरुषः। नञ्यतत्पुरुषः तस्य पंचमी विभक्तिः, पंचमी एकवचनान्तम् अनृच्छः इति। नाम ऋच्छ धातु भिन्नस्य इत्यर्थः। ऋच्छ भिन्नः इति।
ऋच्छ भिन्नस्य इजादेः धातोः यदि धातुः इजादिः स्यात् इच्छ इति प्रत्याहारः इ उ ऋ ल ए ओ ऐ औ च एते वर्णाः धातोः आदौ स्युः तदा सः धातुः इजादिः इति कथ्यते। इजादेः गुरुमतः धातोः गुरुमतः नाम गुरुः अस्य अस्ति इति गुरुमत् गुरु अस्य अस्ति इति गुरुमत् तत्र लघुसंज्ञा गुरुसंज्ञा च अस्माभिः पूर्वं दृष्टाः संज्ञाः दृष्टाः पूर्वं ह्रस्वं लघु संयोगे गुरु दीर्घञ्च इति गुरुसंज्ञाविधायकानि लघुसंज्ञाविधायकं सूत्रं गुरुसंज्ञाविधायके द्वे सूत्रे अपि स्तः। सा एव गुरुसंज्ञा अत्र निर्दिष्टा गुरु इति गुरुमतः इति। गुरुमान् धातुः यदि धातौ कश्चन गुरुसंज्ञको वर्णः वर्तते तर्हि सः धातुः गुरुमान् इति कथ्यते। तस्य तस्मात् गुरुमतः इति पंचमी। गुरुमतः इजादिः स्यात् गुरुमान् च स्यात् धातुः तदैव तस्मात् धातोः परः आम् प्रत्ययः स्यात्। कदा? लिटि परे। पूर्वमस्माभिः आम् प्रत्ययः दृष्टः कुत्र? गोपायाञ्चकार गुप धातु तत्रापि आम् आसीत्। तत्रापि आम् अभवत्। तत्र किं सूत्रमासीत्? तत्र आय प्रत्ययः आदौ आसीत्। गुपु धूप विच्छिपणिपनिभ्य आयः इति आय। तदनन्तरं कास् प्रत्ययादाम् अमन्त्रे लिटि इति आम् आसीत्। कास्यनेका च आम् वक्तव्यः इति वार्तिकं दृष्टम् इति मन्ये। अत्र तु आय नास्ति, अत्र आय प्रत्ययः नास्ति, अत्र साक्षात् आम् प्रत्ययः एव भवेत्। तत्र आय प्रत्ययः आदौ तदनन्तरम् आम् प्रत्ययो भवेत् का लिटि आम् इति। किन्तु अत्र आम् एव भवेत्। इजादेश्च गुरुमतो नृच्छः इजादिः यो धातुः गुरुमान् ऋच्छत्यन्यः ततः आम् स्यात् लिटि। इजादिः यः धातुः इजादिः न केवलम् इजादिः किन्तु गुरुमान् अपि इजादिः गुरुमान् धातुः। ऋच्छत्यन्यः ऋच्छति नाम ऋच्छ धातुः ष्टिप् निर्देशः ऋच्छ इति धातुं विहाय
ऋच्छ विहाय ऋच्छत्यन्यः यः धातुः ततः तस्माद्धातोः परः आम् स्यात् आम् प्रत्ययः स्यात्। लिटि कदा आम् प्रत्ययो भवेत् यदा लिट् वर्तते लिटि परे यदा लिट् परे स्यात् तदा धातोः आम् प्रत्ययः स्यात्। अत्र एधधातुः अपि इजादिः गुरुमांश्च कथं गुरुमान् ए इति ए इत्यस्य गुरुसंज्ञा कथं भवेत् दीर्घञ्च इति दीर्घञ्च इति गुरुसंज्ञा भवेत्। तस्मात् इजादेः गुरुमतो नृच्छः इति लिटि परे आम् आगमो भवेत्। ततः परं किं भवति इति अग्रे पश्यामः। नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तुकामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्।